दृश्यते खलु? दृश्यते। अहं पठामि महोदय। पठतु। ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यावहा शुक्लां ब्रह्मविचारसारपरमा माध्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। धन्यवाद भगिनी। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। सर्वेषाम् आगतानां स्वागतं करोमि। स्क्रीन् दृश्यते वा? श्लोकः दृश्यते वा? आं महोदय। अस्तु। सम्प्रति रघुवंशस्य प्रथमसर्गस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। एतावत्पर्यन्तं सप्तषष्टिनां श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। सन्ततेः अभावात् सुदक्षिणादिलीपौ कुलुगुरोः वसिष्ठस्य आश्रमं गच्छति। पुनश्च यथा आतिथ्यक्रियायाः समाप्तं भवति तदा वसिष्ठः दिलीपं पृच्छति, राज्ये सर्वं कुशलं वा इति। राज्ये केवलं कुशलम् इति न, परन्तु राज्यस्य सप्तेषु अङ्गेषु कुशलं विद्यमान अस्ति न वा इति पृच्छति इति अर्थः। पञ्चभिः श्लोकैः दिलीपः वसिष्ठाय उत्तरं ददाति यत् यदा भवान् एव अस्माकं देवीनां मानुषीणां च आपदां प्रतिहर्ता असि इति वदति। एकैकेन उदाहरणेन सः वदति एकैकस्मिन् श्लोके यदा मानुषी आपदः कथं भवति। शत्रूणाम् आक्रमणं, यदा शत्रवः आक्रमणं कुर्युः तस्मिन् समये भवान् एव अस्मान् रक्षयति। कि कथम् इति चेत् त्वं तव मन्त्रैः एव मम शत्रून् पराजयति स्म इति वदति। पुनः मम क्षराः केवलं प्रत्यक्ष लक्ष्यं भिद्यन्ति। ये मम समक्षम् आगच्छन्ति तान् शत्रून् अहं हन्तुं शक्नोमि, परन्तु भवता तो दूरात् एव शत्रून् विनश्यति इति अर्थः। पुनश्च मम प्रजाः वर्षाणि जीवन्ति। केवलं जीवन्ति इति न, आतंक विहितः जीवन्ति। प्रकोपः अपि नास्ति, प्रकोपमुक्ताः सन्तः जीवन्ति। एतस्य कारणं केवलं तव ब्रह्मवर्चसम् इति दिलीपः वदति। त्वया एवं चिन्तमानस्य मम सम्पदः अपि अविच्छिन्नः भवति इति दिलीपः वदति। तर्हि सर्वस्मिन् दिक्षु अहं कुशली अस्मि इति वक्तुं शक्नोमि।
परन्तु मम सन्तानः नास्ति, सन्ततिः नास्ति। अतः मम चिन्ता अस्ति। त्वया तव स्नुषायां मया सदृशी प्रजा मया न दृष्टं। तादृशं माम् इयं मेदिनी रत्नसुः अपि रत्नदात्री अपि सद्वीपा अपि मां न तोषयति, न प्रीणाति, न अवति इति वदति। पुनः सन्ततेः कारणं किं, सन्तति आवश्यकी, परन्तु किं कारणेन आवश्यकी इति द्वाभ्यां श्लोकाभ्यां वदति। मम पितरः यदा अहं तर्पणं करोमि, स्वधाः अहं पितृभ्यः अर्पयामि, तस्मिन् समये ते प्रकामभुजः न भवेयुः। यथेष्टं मनसि यत् आगच्छति तादृशं खादितुं न शक्नुयुः। किमर्थम् इति चेत् ते स्वधा सङ्ग्रहणं कुर्युः। इदानीम् अहं करोमि, परन्तु मम सन्ततिः न भविष्यति चेत् मम अनन्तरं, मम मरणानन्तरम् अन्य कोऽपि पितृभ्यः समर्पणं वा स्वधा अर्पितुं न शक्नुवन्ति। अतः ते किमपि भोजनं न प्राप्नुयुः इति धिया ते स्वधा सङ्ग्रहणं कुर्युः इति दिलीपः आशङ्के। पुनः यदा तर्पणम् अहं करोमि, तस्मिन् समये मया आवर्जितं जलं ते हस्ताभ्यां स्वीकुर्वन्ति, परन्तु दीर्घनिश्वासैः जलम् उष्णीकृत्य पिबन्ति। मनसि सन्तापः जायते, तेषां मनस्सु सन्तापः अस्ति, दुःखितः ते सन्ति, अतः दीर्घनिश्वासः त्यजन्ति। अनेन हस्ताभ्यां हस्ते विद्यमानं जलम् उष्णीभवति। तादृशं जलं ते पिबेयुः इति दिलीपः वदति। एतावत् पर्यन्तम् अस्माभिः पूर्वस्मिन् वर्गे दृष्टम्। अद्य 68तमश्लोकात् आरभ्य वयं पठामः। सः किं वदति? सोऽहमिज्यावशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। सोऽहमिज्यावशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। सोऽहं, कीदृशम् अहं? यस्य पितरः प्रकामभुजः न सन्ति, यस्य पितरः उष्णीकृत्य जलं पिबति, दीर्घनिश्वासैः उष्णीकृत्य जलं पिबति, तादृशः अहम्। इज्या विशुद्धात्मा, इज्या इत्युक्ते यज्ञकर्मणादि, तेन अहं विशुद्धः भवामि, अहं पूतः भवामि, पवित्रं भवामि, अहं प्रसन्नचित्तः अस्मि। तेन देव ऋणात् अहं मुक्तः भविष्यामि। परन्तु मम सन्ततिः नास्ति, प्रजालोपेन कारणेन अहं पितृऋणात् मुक्तः न भविष्यामि। तेन कारणात् अहम् अन्धकारमयः अस्मि। अनन्तरं किं वदति? अहं प्रकाशमानः अपि अस्मि, तमसः अपि मम मनसि अस्ति, अन्धकारमयः अपि अस्मि। कथं प्रकाशमानः अस्मि? यदा अहं यज्ञ आदि कर्माणि करोमि, मनसि प्रसन्नता जायते, यतोहि देवानां ऋणात् अहं मुक्तः भविष्यामि। प्रकाशमानः अस्मि, परन्तु प्रजाः नास्ति, सन्ततेः अभावात् मम चक्षुः निमीलितः अस्ति। अन्तः इत्युक्ते अन्धकारमयः अस्मि, तमोमयः अहम् अस्मि। एकस्मिन् पक्षे अहं प्रकाशमानः अपि अस्मि, एकस्मिन् पक्षे अन्धकारमयः अपि अस्मि। तत्र एका उपमा ददाति, कथं लोकालोक अचलः इव।
अस्माकं पुराणेषु लोकालोकः इति एका पर्वतशृङ्खला इति मन्यन्ते। इति बृहत् शृङ्खला अस्ति। सप्त समुद्राः सप्त सागराः तस्याम् अन्तर्भूताः भवन्ति। सूर्यचन्द्रमसौ तारानक्षत्राणि आदि अपि तस्याः शृङ्खलायाम् अन्तर्भूताः भवन्ति। तर्हि श्रृङ्खलायाः अन्तर्भागे प्रकाशमानः भवति, परन्तु बहिर्भागे तो प्रकाशः नास्ति, सूर्यः नास्ति, चन्द्रः नास्ति, अतः अन्धकारमय, सर्वदा अन्धकारमयः भवति। तादृशम् अहम् अपि एकस्मिन् पक्षे प्रकाशमानः अस्मि, एकस्मिन् पक्षे अन्धकारमयः अस्मि। लोकालोकः अचलः इव अहं भवामि इति दिलीपः इदानीं वदति। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। का वदति, को वदति वा? हाँ हाँ, भवानी वदतु। महोदय धन्यवादः। न दृश्यते इदानीम्? आमां दृश्यते सोऽहम्, आं महोदय। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। पुनः वदामि वा? हाँ, एकवारं दक्षा भगिनी वदतु। सोऽहमिज्या विशुद्धात्मा प्रजालोपानिमीलितः प्रकाशश्च लोकालोक इवाचलः। पुनः एकवारं वदतु। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च अप्रकाशश्च प्रकाशश्च लोकालोक इवाचलः। उत्तमं। केयूर महोदय। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। उत्तमम्। इदानीं सन्धिविषये वक्तुं शक्नोति वा? आदौ पदच्छेदं कुर्यात्। पदच्छेदं करोतु। Shall I do it or? हाँ, you do it. Yeah. सः अहम् इज्या विशुद्धात्मा प्रजालोपनिमीलितः one word प्रकाशः च अप्रकाशः च लोकः अलोकः इव अचलः। उत्तमम्। अत्र इज्या विशुद्धात्मा समस्तपदमस्ति, लोकालोकः अपि समस्तपदमस्ति। उत्तमम्। इदानीं सन्धिविषये वदतु। सः अहं विकारस्य उकार कस्य विसर्गस्य उकार स उ and then that becomes gunadesh. Then and there is also a purva rupa sandhi. Sa aham ijya vishuddhatma prajalopanimilitah prakashascha visargasya sakaradesh plus shutva sandhi. shutvam प्रकाशश्च अप्रकाश
सवर्ण दीर्घ संधि उत्तमम्। अप्रकाशश्च अगेन विसर्गस्य सकारादेश शुत्व संधि उत्तमम्। लोकः अलोकः न, समस्तपदमस्ति। ओके इव अचल सवर्ण दीर्घ समस्त हाँ पदम हाँ, इव अचल सवर्ण दीर्घ संधि उत्तमम्। लोकालोकः अधिकम् इव विसर्गस्य लोप भवति विसर्गस्य लोपः भवति। केन कारणेन अभूत्? विसर्गस्य आफ्टर विसर्ग वी हैव वॉवेल ह्रस्व अकारात् विहाय यत् कोऽपि स्वरः भवति चेत् तस्य लोपः भवति। अत्र पश्यतु, सः अधिकम् अहं, विसर्गस्य उत्वम् अधिकं गुणादेशः अधिकं पूर्वरूपसन्धिः, सो अहं। प्रकाशः अधिकं च, विसर्गस्य सकारादेशः अधिकं श्चुत्वं, च अधिकम् अप्रकाशः सवर्णदीर्घसन्धिः, अप्रकाशः अधिकं च, विसर्गस्य सकारादेशः श्चुत्वं, लोकः अधिकम् अलोकः सवर्णदीर्घसन्धिः, लोकालोकः। लोकालोकः अधिकम् इव, विसर्गस्य लोपः, इव अधिकम् अचलः सवर्णदीर्घसन्धिः। अचलः इत्युक्ते पर्वतः। लोकालोकः पर्वतः इव, अहं प्रकाशमानः अपि अस्मि, अप्रकाशमानः अपि अस्मि। यज्ञादिकरणेन देवानां ऋणात् मुक्तः सन्नपि पुत्रस्य अभावेन पितॄणां ऋणात् मुक्तः न भविष्यामि इति लोकालोकेन पर्वतेन समानः अस्मि इति वदति। भावार्थं पश्यामः। एतावत् पर्यन्तं कापि शङ्का अस्ति वा? न महोदय। रीटा भगिनी विलम्बेन आगच्छति, किञ्चित् प्रश्नः अस्ति वा? अवगन्तुं शक्नोति वा? प्रश्नाः सन्ति किन्तु अग्रे गच्छतु। न, प्रश्नः स्यात् स्युः चेत् निश्चयेन प्रष्टव्याः। वदतु, पृच्छतु। सन्धि सन्धिविषये। सन्धिविषये कर्तुम् इच्छामि। सन्धि करोतु। सः अहम् इच्छा विशुद्धः आत्मा एतस्मिन् सन्धेयः नास्ति। सः अधिकम् अहं, सोऽहम्। सोऽहम् इच्छा विशुद्ध आत्मा, विशुद्ध आत्मा। प्रजा लोप, प्रजा लोप समस्त निमिलितः, प्रकाशः च अप्रकाशः च, लोकः अलोकः इवाचलः। सन्धयः के सन्धयः सन्ति इति वक्तव्यं खलु? के सः अहं विसर्गस्य लोपः। कुत्र लोपः जातः? लोपः नास्ति, विसर्गस्य लोपः नास्ति। ध्यानेन पश्यन्तु। विसर्गस्य उत्वं पश्चात् गुणसन्धि सो, सः सो। पुनः एक पुनः अस्ति उकारस्य अवग्रहः। उकारस्य अवग्रहः कथम्? अरे अकारस्य अवग्रहः। डायरेक्ट् अकारस्य अवग्रहः भवति वा? न, विसर्गस्य पश्चात् स्वरः अस्ति। न, मया किं पृष्टव्यम् इति, सः विसर्गः अस्ति, अहम् इति अन्यपदमस्ति। तर्हि सकारस्य विसर्गस्य अनन्तरम् अहम् इति पदमस्ति। तर्हि सन्धयः के भवेयुः अत्र?
विसर्गस्य पश्चात् स्वरः अस्ति, अकार अस्ति, तर्हि तर्हि अवग्रहः अस्ति। अवग्रहः तो अस्ति इति तो अहमपि द्रष्टुं शक्नोमि, केन कारणेन अस्ति इति अहं प्रष्टुम् इच्छामि। स्वरकारण, स्वर अकार अस्ति। अत्र पश्यतु, सः अच्छा। अधिकम् अहं, यथा केहोर्महोदयेन उक्तं, विसर्गस्य आदौ उत्वं भवति, उत्वं भूत्वा गुणादेशः भवति, गुणादेशः भवति। तर्हि सो अधिकम् अहम् इति तिष्ठति खलु, सो अधिकम् अहम्। इदानीं पूर्वरूपसन्धिः कर्तव्यम्, पूर्वरूपसन्धिः कर्तव्यम्। ओके, तर्हि सोऽहम्। अस्तु अस्तु अस्तु, सोऽहम् इच्छा विशुद्धात्मा प्रजा लोप निमीलितः सन्धि नास्ति, प्रकाशः च अप्रकाशः च जस्त्व संधि, लोक जस्त्व संधि कुतः आगच्छति? चस्त्व नहीं तो चस्त्व, चकार। सम्यक् सम्यक् वक्तव्यं, शुद्धं वक्तव्यं। प्रकाशः भगिनी साहाय्यं हाँ। करोतु, दक्षा भगिनी साहाय्यं करोतु। नहीं, सा एव वदति। न न न, भवती एव वदतु, परन्तु दक्षा भगिनी साहाय्यं करोतु। प्रकाशः तो सुत्व संधि भवति, सकारादेशः अनन्तरं श्चुत्वम्। अस्तु, प्रकाशश्च पुनः श्चुत्व संधि। लोकः अलोकः, लोक अलोकः, तो लोक तो विसर्गस्य लोप भवति, लोकालोक तो सवर्ण दीर्घ संधि भवति, सवर्ण दीर्घ लोकालोकः, लोकालोक सवर्ण दीर्घ संधि। इव अचलः, लोकालोकः अधिकम् इव, एट्ले विसर्गस्य लोपः अपि अस्ति। इव अचलः, तदपि सवर्ण दीर्घ। केवल महोदय प्रश्नः अस्ति वा? सः अहम् इच्छा विशुद्धात्मा। यः शब्दः समस्तपदम् अस्ति वा संधि अस्ति, कथं निश्चयं? न संधि यदा समस्तपदं क्रियते चेत् निश्चयेन संधि कर्तव्यम्। तस्मिन् यदा समस्तपदम् अस्ति अथवा शब्दस्य यदा पदस्य निर्माणं भवति, तस्मिन् सन्दर्भे संधिः यदा आवश्यकमस्ति चेत् निश्चयेन कर्तव्यं। वाक्ये संधिः विवक्षितम् अस्ति। यदा भवन्तः कोऽपि वाक्यं लिखन्ति चेत् वाक्ये पदेषु संधिः कर्तुमपि शक्नुवन्ति, न कर्तुमपि शक्नुवन्ति, भवतः विवक्षा, परन्तु समस्तपदे निश्चयेन कर्तव्यम्। यदा पदं भवति तिङन्तं पदं वा सुबन्तं पदं, यदा तेषां निर्माणं भवति, तस्मिन् यदा संधि प्राप्नुवन्ति तद् निश्चयेन कर्तव्यः। अस्तु, एतावत् पर्यन्तं सर्वे अवगम्यते वा? भावार्थः यथा लोकालोकः पर्वतः अन्तः भागे सूर्यसम्पर्कात् बहिः तमोव्याप्तया च प्रकाशः च अप्रकाशः च भवति, अन्तर्भागे प्रकाशमानः भवति, बहिर्भागे अन्धकारमयः भवति। तादृशमेव यज्ञादिकर्मणा देववर्णविमुक्तोऽहं प्रसन्नचेताः अस्मि, किन्तु पुत्राभावेन पितृणस्य अविमोचनात् कुण्ठितचेताः संजातः अस्मि।
देवर्णात् मुक्तः। अविमोचनात् अविमोचनात् बन्धनस्य मुक्तः न भवामि, विमोचनं न भवति तस्य। देवर्णात् मुक्तः अस्मि, अनेन प्रकाशमानः अस्मि। मम देवऋणं नास्ति, अतः अहं प्रकाशमयः अस्मि। परन्तु पितॄण ऋणात् विमुक्तः अस्मि, अनेन अन्धकारमयः अस्मि। So I don't have any debt regarding the devas. I am doing able the tapa, dana, yagadi karmanam. But for my ancestors, I will not be able to do anything more once I depart from this world, because I don't have any progeny that will take care of the swadha or for the pitara. Sir, Kuntitam means Dukkam also we can tell, no sir? Which one? Kuntitam, Dukkam also we can use, no? Kuntitam is obstacle. Obstacle, stunted. Yeah. अत्र मया नीलवर्णे पदद्वयं लिखितमस्ति। अस्मिन् सन्धिः वदतु। रक्षा भगिनी वक्तुं शक्नोति वा? देवर्ण विमुक्तो अहम्, सन्धिः वक्तव्यम्। देवर्णात् देवः देवर्णात् तो पंचमी विभक्ति अस्ति। विभक्ति न, संधि संधि। देवर्णः हम यां पृच्छामि सा एव वदतु कृपया। हस्तमुन्नयतु, यदि मनसि भवती जानन्ति चेत् हस्तमुन्नयतु, अहं पृच्छामि। देवर्णात् देवर्ण, एतस्मिन् पदे कः सन्धिः भवति? देवर्ण। देवर्ण अत देवः न देवर्ण पदद्वयं वदामि, हम पदद्वयं वदामि। देव अधिकं ऋण, देव अधिकं ऋण। इदानीं वदतु, देव अनयोः मध्ये कः सन्धिः भवति? णत्वं भवति। कुतः णत्वम् आगच्छति अत्र? णत्वं सन्धेः मध्ये नास्ति खलु। विसर्गस्य गुणसन्धि, उत्तमं। देव अधिकं ऋण, अर् इति आदेशः भवति। देवर्ण। देवर्ण आदेशः भवति। पितॄणस्य, इदानीं पितॄणस्य पद्मावती भगिनी वदतु। अन्म्यूट् भवतु। आं महोदय, अत्र प्रकृतिभाव ऋते प्रकृतिभाव अस्ति इति अहं चिन्तयामि। पितृऋणस्य योजनेन पितृऋणस्य अत्र ऋते प्रकृतिभाव भवति महोदय। अत्र सवर्णदीर्घ भवति। विकल्पेन सवर्णदीर्घसन्धिः, परन्तु प्रकृतिभावमपि पितृऋणस्य तदपि चलति। पितृ अधिकं ऋण, सवर्णदीर्घसन्धिः। आम्, सवर्णदीर्घसन्धिः अपि अस्ति, प्रकृतिभाव अपि अस्ति, सवर्णदीर्घसन्धिः अपि अस्ति। उत्तमं, धन्यवादः। प्रकृतिभावः अस्ति चेत् पितृऋण एव भवति वा? पितृऋणं तस्य। यदि वयं पितृणस्य यदा वयं वदामः तर्हि निश्चयेन अत्र सवर्णदीर्घः कर्तव्यः। यदा पितृऋण अहं पृथक् पृथक् लिखामि, यदा सन्धिः नास्ति चेत् अहं संयोज्य न लिखितुं शक्नोमि खलु। अत्र पितॄण इति मया लिखितं, तर्हि सवर्णदीर्घसन्धिः। पितॄण अवगम्यते वा? अवगन्तुं शक्नोति वा सर्वे? आम् महोदय।
अस्तु। पुत्रस्य अभावात् पितॄणां ऋणात् मुक्तः अस्मि, मुक्तः नास्मि। मम पुत्रस्य अभावः अस्ति, अतः मलिनचित्तः दुःखी च अस्मि। पितॄण विषये अप्रकाशः अस्मि, अंधकारमयः अस्मि। यथा लोकालोकः पर्वतः कदाचित् प्रकाशमानः भवति, कदाचित् अप्रकाशमानः भवति, तादृशम् एव मम जीवने अपि प्रकाशश्च अप्रकाशः भवति इति श्लोकस्य अर्थः। सोऽहमिज्या विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचलः। इदानीम् इंग्लिश मीनिंग में आलेखितम् अत्र। I therefore with my soul purified by the performance of sacrifices but obscured by want of sun am both shining and not shining like the mountain Lokaloka, which is lighted on one side and dark on another side. पद पदार्थ अथवा अन्वयार्थ वयं कुर्मः। सः अहं कीदृशम् अहं मदनान्तरं सन्ततेः अभावात् यस्य पूर्वजाः अतृप्ताः भवेयुः तादृशः अहं। मम सन्ततिः नास्ति, मम अनन्तरं मम पितरः भोक्तुं यथेष्टा भोक्तुं न शक्नुयुः, जलपानम् अपि उष्णीकृत्य पिबेयुः, तादृशः अहं, सो अहम्। इज्या विशुद्धात्मा यज्ञादि कर्मणा देवर्णात् मुक्तः, अतः पूतचित्तः, पूतचित्तः पवित्रः, पूतचित्तः प्रसन्नचित्तः इति। प्रजालोप निमीलितः संतानस्य अभावात् पितॄणात् अमुक्तः, सन्ततेः अभावेन नेत्राभ्यां निमीलितः मया। निमीलितः वयं नेत्रे निमील्य किमपि आराधनां कुर्मः वा ध्यानं कुर्मः तर्हि अस्माकं समीपे अंधकारमय भवति। वयम् अस्माकम् अन्तः भागे अंधकारमय भवति, किमपि न द्रष्टुं शक्नुमः। मम परिस्थितिः अपि तादृशी एव अस्ति। एकस्मिन् पक्षे अहं प्रकाशमानः अस्मि, एकस्मिन् पक्षे अंधकारमयः अस्मि इति दिलीपः वदति। अत्र कुत्रचित् अपि दिलीपः न वदति यत् मम राज्यस्य कृते मम पुत्रस्य आकांक्षा वर्तते। He is not selfish. It's not at any time telling that I need a son to continue my legacy or for my kingdom. Who will take care of my kingdom after me? Never at any point of time he says that. He's only saying that it is for my Pitara I want, not for me. लोकालोकः अचलः इव। लोकालोकः इति कश्चन पर्वतः अस्ति, तस्य अन्तः सूर्यसम्पर्कात् प्रकाशितः भवति, बहिः तु तमोवाप्त्या अन्धकारः भवति। दृश्यः अदृश्यः तादृशः। अचलः इत्युक्ते पर्वतः। प्रकाशः प्रकाशमानः, अप्रकाशः अप्रकाशमानः, तमोमयः अन्धकारमयः। अस्मि वर्ते। एतेन चित्रेण वयम् आकांक्षाक्रमः कर्तुं शक्नुमः। अस्मि इति अस्माभिः अध्याह्रियते क्रियापदम्। कः अस्मि? अहम्। कीदृशः अहम्? प्रकाशश्च अप्रकाशश्च अहम् अस्मि। पुनः कीदृशः? सः। पुनः कीदृशः? इज्या विशुद्धात्मा यज्ञादि कर्मणा पवित्रचित्तः अहम् अस्मि। पुनः कीदृशः? प्रजालोप निमीलितः प्रजासन्ततेः अभावात् अंधकार व्याप्तम् अस्मिन् सः इति अहम् अस्मि। कः इव अस्मि? लोकालोकः अचलः इव। लोकालोकः पर्वतः इव अहमपि अस्मि।
सह अहम इज्या विशुद्धात्मा प्रजालोप निमीलितः लोकालोकः अचलः इव प्रकाशः च अप्रकाशः च अस्मि. So it's a very easy, comparatively very easy shloka. They're not too much of difficult words. So what is he trying to say? That because I am doing so many yagna, I'm giving alms, I'm giving so many of dhanam. So I am getting pure or pavitram by that my karmani. So it is said that when we do some sort of tapah dhanam cha, so we get free from the debts of the gods or devas. But what about my pitaraha? Ek nimisham, Keur Mahoday. What about my pitaraha? I have to give them because they have fed me throughout my life. I have to fed them also, right? Yada vayam श्राद्ध पक्षे वया तर्पणं कुर्मः तस्मिन् समये वयं स्वधा अपि अर्पयामः तेभ्यः पुनः जलम् अपि दास्यामः. तस्मिन् समये यदा मम अनन्तरं मम मरणानन्तरं मम सन्ततिः न स्यात् तर्हि ते कदाचित् प्रकामभुजः न भवेयुः, यथेष्टां भोक्तुं न शक्नुयुः. They swadha sangrahanam kuryuhu. I mean, they are trying to save whatever food they have got till date, because they know after me there is no one to give them the food. So whatever they are eating something and they are saving for the future. Similarly, whatever water I am offering them, they are receiving through their hands, but while they are drinking them, because of the hot, warm nishwasaha, because they are very dukkhitaha, and because of that they are doing dirgha nishwasaha. Anena jalam haste yat jalam asti maya dayamana jalam asti iti kinchit ushni bhavati. Tat jalam ते पिबेयुः इति दिलीपः आशंके शंका करोति कदाचित् स्यात् इति. केयूर महोदय भवतः प्रश्नः. Yeah, two questions. Saha and aham. So he is describing about himself, but in third person. Yeah, this is a type of usage we find in the Tritiya Sarga also. Okay. And it is to imply what type of that type of person, aham. We have given 3 to 4 references in the past. So he is connecting that references with him. I am that sort of person whose forefather is not satisfied with the food I am offering, whose fathers are not satisfied with the water I am offering. That sort of a person I am. So he's connecting between the slokas. So this is frequently used. This set of usage is frequent in the Sanskrita Vangmayam. But it's in first vibhakti, yeah. Saha. It's not like saha aham, because aham, it is a visheshana of aham. Kidrishaha aham, saha aham, visheshana. Tari samana vibhakti eva bhavet. And the second question is Loka Parvata. Is it imaginative Parvata or yes. Asmakam Puraneshu iti manyate yat dirgha Parvata Shrinkhala asti iti. So it's a huge chain of mountains. Everything, the entire universe has been encompassed by that Parvat mountain, that mountain Shreni, Shrinkhala. Even the sun, moon, whole universe, including the stars and nakshatradi, everything and the 7 seas, all are included within the Loka mountain chain or Shrinkhala. So
when the Chandraha api asti, Suryaha api asti, तस्मिन् निश्चयेन प्रकाशमानः भवति, अन्तभागः प्रकाशमानः भवति, बहिर्भागः तु अदृश्य किमपि प्रकाशः न प्राप्यते, अतः तपोमयः तर्हि अन्धकारमयः भवति, तमोमयः भवति. So this is an imaginary mountain. Maybe at this current time we don't see, maybe at that time maybe that was the case. Any other question? अस्तु, व्याकरणंशः प्रतिं गच्छामः. सः इदानीं एकैकं कृत्वा वदेयुः. सः, भवानी महोदय, सः तत् तत्सर्वम् अन्य कोऽपि मा वदतु. सर्वनामः तद् दकारान्त इदं शब्दस्य, इदं शब्द कुतः आगच्छति? न इदं न दक् मत् तत् न विस्मृतवान् महोदय, क्षम्यताम्. अन्य कोऽपि वदतु. दक्षा भगिनी वदतु. सः तत् दकारान्त सर्वनाम तत्शब्दस्य प्रथमा विभक्ति सः. उत्तम. पुल्लिंग अस्ति. पुल्लिंग शब्द. दकारान्त तद् सर्वनाम शब्द पुल्लिंग प्रथमा एकवचन. हाँ, प्रथमा एकवचन. अहम. केयूर महोदय. अहम सर्वनाम अस्मद् दकारान्त त्रिषु लिंगेषु समानार्थ प्रथमा विभक्ति एक वचन. उत्तम. इज्या विशुद्धात्मा समस्त पदमस्ति. मनोरमा भगिनी प्रयतते वा? इज्या विशुद्धात्मा. Ijya is yagna karmana and vishuddhatma. So there are 2 to 3 try and understand. There are 2 to 3 words inside. So we have to first differentiate, take 2 words at a time, do the samasa vigraha, and accordingly when the pada anta linga vachan. विशुद्धः आत्मा कर्मधारय. इज्या विशुद्ध आत्मा तृतीया तत्पुरुष. इज्यया विशुद्धात्मा तृतीया तत्पुरुष. इज्यया विशुद्धात्मा यस्य सः बहुव्रीहि. अच्छा, बहुव्रीहि. इज्यया विशुद्धात्मा यस्य सः. So these are all visheshana of saha or dilipaha. So is it nakaranta shabda? Atman. Atman. Pullinga shabda. Nakaranta pullinga. Ha. Vishuddhatman shabda. Cha eva avyayam atra pashyatu. Vishuddha atma. Vishuddhatma visheshana purvapada karma dharaya samasaha. इज्यया विशुद्धात्मा यस्य सः. इज्या विशुद्धात्मा बहुव्रीहि समासः. नकारान्त पुल्लिंग इज्या विशुद्धात्मन शब्दः प्रथमा एकवचनम्. So when we are doing a samasa, always try and guess the context, what is the where are used, and whether it is used. Definitely it is mostly it is used as a visheshana to the karta or karma or something. So we have to identify whether we are defining a karta or karma or some pradhana padhan, whatever. So based on this we can understand whether it is a samasa or which type of samasa, ordinary tatpurusha samasa or bahuvrihi samasa.
I'll attempt the next one also. प्रजालोप निमीलितः. प्रजालोपनिमीलितः प्रजायाः लोपः षष्ठी तत्पुरुष हम्म, प्रजालोपेन निमीलितः तृतीय तत्पुरुष तत्पुरुष. उत्तम उत्तम. लिंग अंतवचनम. हाँ प्रजालोपोन्मीलितः अकारान्त पुल्लिंग प्रथमा एकवचनम्. उत्तम. अत्र पश्यतु, just see the difference between these two. Ishjya Vishuddhatma, and why we have not done a Bahuri here. When we are doing of an Atma of something, so Atma Yasya Saha, we are not Correct. talking about the Atma, but who is having that Atma. So And here it is a Atma, Bahuri here it is that Samasa. person directly. Yes, we are referring to that person who has a Vishuddhatma. We are not defining the Atma itself. Here we are defining the Nimilitaha person because he has been Prajalopena Nimilitaha, Andhakaramayaha. So we are directly defining that person in a Prathama Vibhakti. So when we are using a Prathama Vibhakti, it is always Tatpurusha Samasa. Dvitiya onwards, it will be a Bahuvrihi. Yasya Saha, Yam Tam, Yasmat Saha. So it's all will be Bahuvri Samasa. निर्भयः निर्भयः वया वदामः. निर्गतः आप भयः यस्मात् सः निर्भयः. निर्गतः आपत् यस् अथवा निर्गतः भयं यस्मात् सः निर्गतम्. So here we are doing a Panchami अर्थे Bahuri Samasa. So you try and guess the Sandarbha or the context why we are using the Samasta Padam. And guess what can it be. So that is why I am trying to get it done by you today. This is our 31st class, and now you must have some sort of idea about the Samasa and Vibhakti and Vyakranamshaha. Loka Lokaha. Padmavati Bhagini. Loka Lokaha. न श्रूयते भगिनी, न श्रूयते. न श्रूयते. गत्वा पुनः एकवारम् आगच्छतु. बहिर्गत्वा आगच्छतु. वयं प्रतीक्षां कुर्मः. महोदय इदानीं श्रूयते वा? हाँ, श्रूयते भगिनी. प्रयत्नं करोतु. लोकालोकः. भवान् पृष्टवान् लोकालोकश्च इति किल? लोकश्च लोकालोकः एव. लोकालोकः, लोकश्च अलोकः, इतरेतरद्वन्द्वमस्ति महोदय. लोकश्च असौ अलोकश्च. लोकश्च असौ अलोकश्च. इतरेतरद्वन्द्वसमासः. इदानीं लोकालोक लिमीलितः नायते इति अन्यत्र. इदानीं लोकः इत्युक्ते किं? यत् लोक्यते, यत् वयं द्रष्टुं शक्नुमः इति लोकः. न द्रष्टुं शक्नुमः इति अलोकः. लोक्यते इति लोकः, न लोक्यते इति अलोकः. कर्मधारय समासः. कर्मधारय अकारान्त पुल्लिंग प्रथमा विभक्ति. कर्मधारय भवति, द्वन्द्व भवति च असौ द्वन्द्व भवति वा? यदि द्वन्द्व भवति चेत् लोकालोकौ भवति वा?
हाँ, लोकालोको भवति इति कर्मधारः एव। तर्हि आम् प्रकाशः, प्रकाशते इति प्रकाशः, कारान्त पुल्लिंग प्रथमा एकवचन। अप्रकाशः, न प्रकाशते इति अप्रकाशः, नञ् तत्पुरुष समासः, न प्रकाशः अप्रकाशः नञ् तत्पुरुष, अकारान्त पुल्लिंग प्रथमा एकवचन। अचलः, न चलः, नञ् तत्पुरुष समासः, अकारान्त पुल्लिंग प्रथमा एकवचन। अगजः, पर्वतः, अगजानन पद्मार्कं वयं गायामः खलु, अगजः इति अपि पर्वतः। येन एतावत् पर्यन्तं श्लोकस्य पारायणं न कृतं ते प्रयत्नं कर्तुं यदा इच्छन्ति चेत् कुर्युः। आम् सोऽहमिच्छा विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च प्रकाशश्च लोकालोक इवाचलः। उत्तमम्। अत्र भगिनी एक माम् उत्तरं ददातु मह्यं। लोकालोकः लोक इति अस्ति, अनन्तरम् इव इति अस्ति, अत्र सन्धिः भवति न वा? अत्र अकार अस्ति, अन्य कोऽपि मा वदतु। अत्र लोकालोक इति अकार अस्ति, अनन्तरम् इकार अस्ति। अत्र विसर्गस्य लोपः, विसर्गः तु अत्र न दृश्यते, लोप भवति। हाँ, परन्तु अत्र लोप भवति न दृश्यते, परन्तु अत्र इदानीं भवितुम् अर्हति न वा? इव अचलः, इव अचल न, लोकालोक अधिकम् इव, विसर्ग नास्ति। इदानीं विसर्गस्य लोप भवति। अनन्तरं विसर्गस्य लोपे कृते संधि भवति न वा इति वदति। लोकालोके वाचलः। ध्यानથી समय સાંભળો। लोकालोकः अधिकम् इव, बरोबर? विसर्गस्य लोपः अस्माभिः कृतः, तर्हि लोकालोक इति विद्यते अत्र। तर्हि ककारस्य अनन्तरम् अकार अस्ति, अस्तु, अनन्तरम् इकार विद्यते। तर्हि इकारयोः मध्ये सन्धि भवितुं शक्यते वा? इदानीम् एतस्मिन् पक्षे, एतस्मिन् सन्दर्भे सो गुणसन्धि वा भवितुं शक्यते न वा इति वदतु। न जानामि। So if I have said lokalokah and iva, so I have done away with the visarga. शक्यते। लोकालोके वा आगच्छति वा? So just keep this in mind. When the visarga is lopa is done, the lopa, no more sandhi can be done. Okay. Even though it is seen that we can do a gun sandhi here, but when the visarga is lopa is done, no more sandhi can be done. Yeah. Thank you. Already Similarly, when we are doing a echo yavaha sandhi, and there is a lopa of yakara and vakara, lopa shakalyasya iti sutrena yakara vakara lopa bhavati. Anantaram यदि किमपि सन्धेः आवश्यकता भवितुम् अर्हति, वयं द्रष्टुं शक्नुमः अत्र गुणसन्धि भवेत् वा सवर्ण दीर्घसन्धि भवितुम् अर्हति, दृश्यते। परन्तु लोपे कृते सति अनन्तरं तत्र सन्धि न भवितुं शक्यते। So just keep it in mind, and that is the reason I have asked this question, just to confuse you whether you know the fact or not. Yeah, thank you. Thank you very much. Sorry, but we did in Soham, yeah? No, we are not doing a lopa here. So this is, we are, it is getting an Uttvam Adesha and Gunadesha. And here it is a lopa of Visarga. So this is a conversion. It is, there is no conversion here. Here in the Soham, we have converted Visarga into Ukara and then done Ukara into Okara by Gunadesha.
So Visarga is not getting deleted. Here, Visarga is deleted. We are not seeing is here. So apparently there is a chance of getting a Gunasandhi here. Akara ikara yoho yogena Gunasandhi pavitum shakyate yatra. केन कारणेन न भवति यत्र यदा लोपः क्रियते चेत् न भवितुं further sandhi is cannot be done. Does that apply to Visarga only or any other as well? साधारण रीत्या विसर्गस्य एव लोपः भवति. यथा यकार वकार लोप अस्माभिः कृतः यथा एचो यवा याव सन्धि मध्ये यकार वकारः लोपः भवति. यत् कुत्रापि लोपः भवति अनन्तरं सन्धि न भवितुं शक्यते अनयोः मध्ये. धन्यवादः. So it is always even we don't see that particular visarga is still there. We cannot see, but it is there. It is barring us from doing any sandhi. So in the shloka Sanjaya Uvacha, right? Gitayaha Prathama Shloke Sanjaya Dhritarashtra Uvacha. So we are doing a visargasya lopa Dhritarashtra and Uvacha. Why not Dhritarashtra Uvacha? Why not? Because it's a visargasya lopa. And once a lope is done, no further sandhi can be done. And why can't we do Utvam here, like in Saha? Where? In Loka Loka. Like if I begin with Loka Loko, like what I did in Aham. Why Loko? There is when we are doing an Utvam, there has to be some reason behind it, right? I cannot do haphazardly. Okay. So we are doing Utvam here because when there is a what I say, Akarha asti atra. So when Visarga Purva there is an Akara and after is also Akara, Hrasva Akara. There is an Utvam, Gunadesha and Purva Roop Sandhi. So the same will happen with the Saha and Esha. It will have a Lopa, Visargasya Lopa. But here, Loka Loka Iva, this is not a Hrasva Akara. It is an Ikara. So we cannot do the Lopa. We cannot do the Purva Roop and Gunasandhi here. Okay. We have to do the Lopa only. Had it been a Loka Loka, or for example, Loka Loku, for example, if I take something like Ukaranta, Ikaranta word, Ikaranta Shabda, so it will have a Refadesha. So you have to Sandhi, you always have to keep in mind. Right? Sandhi is very important both for the entire language and the Samasta Padam. अस्तु अन्यस्मिन् अनन्तरं श्लोकं पश्यामः. अस्मिन् श्लोके सन्देहः नास्ति खलु? Yes, this is a note. According to the Puranic geography, the Lokaloka mountain range is a belt or chain of mountains surrounding the outermost of the 7 seas and dividing the visible world from the region of darkness. Since the sun and the whole firmament of stars roll within the circle, these mountains are lit up on one side and shrouded in the perpetual darkness on the other side. So sunlight doesn't reach there, is that? No, this is all inside the mountain range. So it doesn't go outside. So the outer portion is totally covered in the darkness permanently. No. Now, santatihi आवश्यकता वर्तते. कुत्र कुत्र वर्तते इति इदानीं दिलीपः वदति. He is giving one argument after another why santati is required. Lokantara sukham punyam tapodana samudbhavam santati suddha vanshyahi paratreha cha sharmane.
लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिस्तुद्धवंश्या हि परत्रेह च शर्मणे. So I have spoken in two different dialects. Lokantarasukham punyam, because I have taken a yati here, so I have done the ucharana of a makar. Lokantarasukham punyam tapodana samudbhavam. If I not take a yati, Lokantarasukham punyam tapodana samudbhavam. In that case, it will be nakar. Santati suddhavamshyahi paratreha cha sharmane. हाँ, पद्मावती भगिनी अनुगायतु कृपया. आम् महोदय. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशाहि परत्रेह च शर्मणे. यति नहीं लिया महोदय. फिर से एक बार लिए. ओ लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशाहि परत्रेह च शर्मणे. उत्तम. Now you understand how to do the parayana or ratana. मनोरमा भगिनी प्रयत्नं करोतु कृपया. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशा हि परत्रेह च शर्मणे. I'll try again. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशा हि परत्रेह च शर्मणे. शुद्धवंश्या हि परत्रेह च शर्मणे. अन्य कोऽपि वक्तुम् इच्छति? हाँ, भवानी महोदय. अहं वक्तुमिच्छति. एक निमिष. भवानी महोदय प्रयत्नं करोतु. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशा हि परत्रेह च शर्मणे. रीटा भगिनी. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशा हि परत्रेह च शर्मणे. उत्तम. दक्षा भगिनी. लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंशा हि परत्रेह च शर्मणे. पदच्छेदं करोतु इदानीं. लोक अनंत इदानीं समासस्य आवश्यकता नास्ति. पदानि एव वदेयुः. लोकान्तरसुखं लोकान्तः असुखं पुण्यं तपः तपोदान. दिस् इस् समस्तपदं. समस्तपदम् अस्ति अत्र. तस्य विग्रहः न करणीयः अत्र. तपोदान समुद्भवम् सन्तति शुद्धवंश्या हि परत्रेह अपि समस्तपदमस्ति. परत्रेह न अत्र सन्धिः अस्ति. सन्धि अस्ति. इह परत्र इह च शर्मणे. उत्तमम्. अस्मिन् श्लोके दिलीपः किं वदति? तपसः आचरणेन दानकरणेन यत् पुण्यं सम्पादितं भवति तत् केवलम् अन्यस्मिन् जन्मनि अथवा अन्यस्मिन् लोके सुखं प्रदातुं समर्थं भविष्यति. यदा अहं तपसः दानं करोमि चेत् मया अर्जितं पुण्यं एतस्मिन् लोके किमपि कार्यं न करोति.
यदा मम मरणानन्तरं यदा अन्यस्मिन् लोके अहं गमिष्यामि तस्मिन् लोके मम सुखाय भवति। परन्तु अस्मिन् लोके मम पूर्वजन्मनि कृतानि कर्माणि अनुसारेण मया जीवितं, यदा मम किमपि दुःखम् अपि भवितुम् अर्हति तदपि मया सहनीयं भवति। तर्हि मम अस्मिन् जन्मनि कृतानि पुण्यानि अनन्तरं जन्मनि कार्यं करोति, सुखाय भवति। परन्तु शुद्धवंश्या सन्ततिः, सुपुत्रः सुपुत्री वा शुद्धवंशे जाता सन्ततिः अस्मिन् लोके अपि कल्याणकारकः भवति, परलोके अपि कल्याणदायकः भवति इति दिलीपः विज्ञापयति। लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिशुद्धवंश्या हि परत्रेह च शर्मणे। पवित्रकुले समुत्पन्नः पुत्रः अस्मिन् लोके परस्मिन् लोके च कल्याणं प्रदाति इति सामान्य अर्थः। संधि कोऽपि वदति वा? भवानी महोदय प्रयत्नं करोति वा? महोदय, लोकांतर सुखम, लोकः अंतर, लोक अंतर, लोकांतर सवर्ण दीर्घः, सुखम विसर्ग नोट विसर्ग से अनुस्वारः, अनुस्वार संधि सामान्य संधि अस्ति। वयम् अत्र मया कुत्रापि न लिखितं तत्र अनुस्वार संधि we take it for granted that it is there, we understand everywhere, but you can tell by default it is there. तप अनन्तरं पुण्यमपि अनुस्वार संधि, तपोदानः, तपः दानः, तपः दान तित् समस्तपदमस्ति, अनन्तरं सन्धिः भविष्यति। तप विसर्गस्य उत्तम अनन्तरं गुणः न भवति, गुणः एव अत्र परत्रेह नाम परत्र इह गुणसन्धि तत्र उत्तमम्। सामान्यतः यदा वयं पश्यामः केवलम् एकमेव संधि अत्र अस्ति, परत्रेह, परत्र अधिकम् इह। यथा वयं लोकान्तरसुखं वा तपोदानसमुद्भवम् एतेषु पदेषु अपि सन्धयः सन्ति, परन्तु यदा वयं व्याकरणविषयान् पश्यामः तस्मिन् समये एव तेषां पठनं कुर्मः। So at for now, when we are coming across two words, separate words, and if there is a sandhi in between, we are trying and identifying that. Okay, when there are samasta padam, there will always be a sandhi, right? So when we will do the vyakranamshaha, pada visleshanam, at that portion of time, we'll take the whole discussion. We'll do the whole operation of that. अस्तु, परत्र इह गुणसन्धिः। सामान्यार्थः तपसा दानेन च यत् पुण्यं सम्पादितं तत् केवलं परलोके एव सुखदायकं भवति, परन्तु शुद्धे वंशे उत्पन्नः पुत्रः इह लोके परलोके च सुखदायकः भवति। अत्र केवलं पुत्रस्य विषये एव लिखितम् अस्ति। अस्मिन् काले सुपुत्रः सुपुत्री वा इहलोके परलोके च सुखदायकः भवति। न दृश्यते वा? शेयर दृश्यते महोदय? दृश्यते। अस्तु। भावार्थः उपवास मौन व्रतादीनां तपश्चर्याणाम् अनुष्ठानेन च
अन्नवस्त्र विद्यादिदानेन च यत् पुण्यम् अर्जितं भवति तत् परलोक सुखाय कल्पते, किंतु शुद्ध वंशोत्पन्ना संततिः जीवन काले संतुष्टिं ददाति, सद्गत्यै चापि कल्पते. So not only for this loka, anantaram paraloke api सह अस्मभ्यं सद्गति ददाति इति अस्माकं कल्पना अस्ति, कल्पनामात्रम्. Religious merit resulting from the performance of penance and acts of charity produces happiness in the next world, but offspring of pure genes leads to bliss in the next as also in this world. So एतावत् पर्यन्तं कोऽपि सन्देहः नास्ति खलु? सन्देहः स्यात् चेत् प्रष्टव्यः, चिन्ता मास्तु. अस्माकम् एव वर्गः अस्ति, कदापि भवितुं भवान् प्रष्टुं शक्नुवन्ति भवन्तः. इति कल्पते स्थाने इति मन्यते अपि वक्तुं शक्नुमः. मन्यते. तपोदान समुद्भवम्, तपस्यया व्रतादेः च दानेन च समुत्पन्नम्, उत्पन्नम् इति पुण्यम्, पुण्यमिति सुकृतम्. लोकांतर सुखम भवति, परलोके सुखाय भवति, सुखकरं कल्पते, भवति कल्पते. हि निष्ठेन भवति शुद्धवंश्या संततिः, शुद्धवंशे जातम् अपत्यं शुद्धवंशे उत्पन्नम्. इह अस्मिन् लोके परत्र च परलोके च शर्मणे सुखाय कल्याणाय भवति, भवति वर्तते कल्पते. These are similar meaning, so synonyms as we say. Now we are coming about the Vakya Vishleshanam Vibhakti. Kriyapadam bhavati. Did we do the in the first thing also, right? We Vakya Vishleshana and Vibhakti. Kriyapadam bhavati. Bhakti prathama vibhaktau punyam lokantara sukham tapodan samudbhavam शुद्ध वंश्या संततिः. चतुर्थी शर्मणे. शर्मन इति प्रातिपदिकं नकारांत शब्द. अव्ययम च हि इह परत्र. अत्र आकांक्षां कुर्मः. शुद्ध वंशे उत्पन्नाः, पवित्र वंशे उत्पन्नाः. न श्रूयते भगिनी? शुद्ध वंश्या ये लिखा है ना, तो उसका वो प्रथमा विभक्ति में कैसे आया? शुद्ध वंश्या संतति का विशेषण है. संतति स्त्रीलिंग शब्द है, संतति ही वो स्त्रीलिंग है, इसलिए शुद्ध वंश्या भी स्त्रीलिंग शब्द है. वंशा तद्धित अस्ति. हाँ, वंशे जाता वंश्या तद्धित. अत्र स्वाभ्यां वाक्यभां वयं अन्वयं कुर्मः. भवति इति क्रियापदम् अस्माभिः अध्याह्यते. भवति किं भवति? पुण्यं भवति. कीदृशं पुण्यं? तपः दान समुद्भवं पुण्यं भवति. किं भवति? लोकांतर सुखं भवति. So this punyam, which is been which we have got by the tapa dana, which will help me in the next world. Sukhaya bhavati. Punyam bhavati. Kidrisham punyam? Tapodana samudbhavam. Tapodanat samudbhavam punyam kidrisham bhavati. Lokantara sukham bhavati. So the first part of the Anvaya for the first line,
तपोदान समुद्भवं पुण्यं लोकांतर सुखम भवति. So it is used for the next birth, not in this birth. Now, what is the santati will do, or Shuddha Vamsha santati will do? Again, bhavati, we take it as atyahara. Karta will be santatihi. Santatihi, kidrishi santatihi, Shuddha Vamsha santatihi bhavati. Punah Shuddha Vamsha bhavati, kim bhavati? Atra iha च परत्र च शर्मणे भवति. इह परत्र इह च शर्मणे भवति. सो शुद्ध वंशा संततिः परत्र पूर्वस्मिन् अथवा अन्यस्मिन् लोके इह अस्मिन् लोके च कल्याणाय भवति अथवा सुखाय कल्पते. तर्हि आकांक्षा कथं भवति? कस्मै संततिः द्वितीया बहुवचन न प्रथमा भवति इति क्रियापदम्. तो पुल्लिंग प्रथमा संतति स्त्रीलिंग शब्द. स्त्रीलिंग शब्द. स्त्रीलिंग शब्द. मति शब्दवत्. ओके. कस्मै भवति शर्मणे. शर्मणे इत्युक्ते सुखाय भवति. का भवति शर्मणे? सन्ततिः भवति. कीदृशी सन्ततिः भवति? शुद्धवंश्या सन्ततिः शर्मणे भवति. कुत्र? इह अस्मिन् लोके. पुनः कुत्र? परत्र च. द्वितीय वाक्यस्य अन्वयः हि शुद्धवंश्या सन्ततिः परत्र इह च शर्मणे भवति. Now the combined anvaya will be tapodana samudbhavam punyam lokantara sukham bhavati. Punah shuddha vamshya santatihi paratra iha cha sharmane bhavati. Got it? Idanim vyakaranamshah samasascha. Punyam पूयते अनेन इति, जिसके द्वारा पवित्र हुआ जाता है. पूयते अनेन इति. अकारांत नपुंसक लिंग प्रथमा विभक्तौ एक वचन शब्द पुण्यम. नकारांत शब्द अकारांत नपुंसक लिंग शब्द. तपोदान समुद्भवम. कः प्रयत्नं करोति? वदतु. केयूर महोदय अनम्यूट भवतु. तपसा दानेन च samudbhavati. No, we take two words at a time. We have three words here: tapa, dana, samudbhavam. Three words at a time. Okay. So we have three words, so we take two at a time. So tapa danena samudbhavati. So first we do the samasa of the first two words. Okay. Tapaha and dana. Tapaha. How do you go? Dana. The tapaha dana cha. हाँ, तो क्या समास हुआ? समस्त पदम उसमें क्या हुआ? द्वंद्व समास. हाँ, तो उसमें द्वंद्व समास में क्या हुआ? तपोदाने, ये समस्त, ये आपको प्रातिपदिक हुआ. तपोदाने ये प्रातिपदिक हुआ. ठीक है. अब अभी तपोदाने न समुद्भवम, तपोदान समुद्भवम, इसके द्वारा इसकी उत्पत्ति होती है, जो प्राप्ति होती है. तपोदानेन समुद्भवम तृतीया तत्पुरुष. अब ये भी है. अब ये किसके लिए बात कर रहे हैं? तपोदानेन समुद्भवम यस्य सह. दैट विल बी बहुव्रीहि. बहुव्रीहि. धन्यवाद महोदय. अत्र यस्य तत् नपुंसकलिंग अस्ति चेत् तपोदाने समुद्भवः यस्य तत्. तपोदान समुद्भवम बहुव्रीहि समास. तपः च तत् दानं च. Tapodane. And why tapodane? Can anyone tell me why tapodane and not tapodana? Dana napunsakalingam asti atah. उत्तमं. तस्य द्विवचनान्त स्वरूपं
फलं फले फलानि फले इति तपोदाने। सो अत्र कः समासः भवति? इतरेतर द्वन्द्व समासः। इतरेतर द्वन्द्व। द्वन्द्व। तपोदाने समुद्भवः कारणं यस्य सः यस्य तत् तपोदान समुद्भवम्। So tapodan, the reason of which tapodana is the punyam. We are defining the punyam here. So tapodana, which is the reason of that particular thing, is tapodana samudbhavam. We are talking about the punyadan, punyam, not tapodanam here. So which we get from tapodanam is the punyam. We are referring to the punyam here. So तपोदाने समुद्भवम यस्य तत्, जो जिसको ये तपोदान से मिलता है वो तपोदान समुद्भवम। तपोदानेन समुद्भवमपि वक्तुं शक्नुमः वा? महोदय, हाँ। पूयते अनेन इति पुण्यम, हम्म। इज इट उपपदा देन? नहीं, इसमें कभी कभी तद्धित शब्द भी होता है और अनेन इति इसमें कृदंत भी आता है कभी कभी। यहाँ पर डायरेक्ट हम लोग नहीं लगा सकते क्योंकि कृदंत करना पड़ेगा, क्योंकि तद्धित करेंगे तो उसको सुबंत के साथ में जोड़ना पड़ेगा। और पू धातु के साथ में आप डायरेक्ट आप वो नहीं क्या बोलते हैं उसको, तद्धितांत नहीं लगा सकते। तद्धित प्रत्यय लगाने के लिए उसको पहले सुबंत करना पड़ेगा। सुबंत के साथ में तद्धित प्रत्यय लगता है और समास भी सुबंत के साथ में ही बनता है। सो पुण्यम, व्हाट इज पुण्यम? वी से पुण्यम पुण्यम, बट व्हाट इज पुण्यम? विच पूयते, जिसके द्वारा हम लोग पवित्र किए जाते हैं। पुण्यः, ओके, सो इज इट अ कृदंत देन? हाँ, उसमें अणकार का आगम होता है। उसमें बाद में उसके सारी प्रक्रिया है उसमें, वो मैंने यहाँ पर नहीं लिखी है और कंफ्यूजन हो जाएगा। So it is not उपपदा then, it is नहीं, तप प्रत्यय। णकार का आगम होगा और बाद में उसमें लगेगा। हाँ, लोकांतर सुखम, लोकांतरम अन्यः लोक इति लोकांतरम, लोकांतरे सुखम सप्तमी तत्पुरुष। अकारांत नपुंसकलिंग प्रथमा एकवचन, लोकांतर सुखम। शुद्ध वंश्यात्र शुद्ध वंशः शुद्धश्च असौ वंशश्च कर्मधारय समास। शुद्ध वंश्या, शुद्ध वंशे जाता अथवा भवा तद्धितांत शब्द। आकारांत स्त्रीलिंग प्रथमा एकवचन। संततिः सम उपसर्गेण सह तन इति धातोः क्तिन् प्रत्ययः। संततिः, जिसमें जिसमें क्तिन् प्रत्यय लगता है, मति बुद्धि गति, ये सभी स्त्रीलिंग शब्द होते हैं। कारांत स्त्री प्रथमा एकवचन। ही और च अव्ययम। इह अस्मिन् काले वा अस्मिन् लोके अस्मिन् देशे वा अव्ययम्। परत्र परस्मिन् काले पर प्लस त्रल, ये त्रल है वो तद्धितांत शब्द है। परत्र तद्धितांत शब्द। शर्मणे नकारांत शर्मन शब्द चतुर्थी एकवचन। श्रु इति धातोः मनिन् प्रत्यय। शर्मन मनिन् प्रत्यय। What is the meaning of shrew? Just hold. Manin. एक सभी कृदंत है। एक मिनट,
न प्राप्नोमि इदानीं। मन को सुख देने वाला। हम न प्राप्तुं शक्नोमि, हम वक्ष्यामि, हम लिखिष्यामि, ग्रुपे गणे लिखिष्यामि, प्रेषयिष्यामि। श्रु अधिकम मनिन प्रत्यय, ये सभी है वो कृदंत है जो आपको क्या बोलते हैं, जो सुबंत के साथ में लगते हैं वो 3 प्रत्यय लगते हैं, सुप प्रत्यय लगते हैं, स्त्री प्रत्यय लगते हैं और तद्धित प्रत्यय लगते हैं, जो नाम पद बोलते हैं उसको, नाम पद के साथ। और जो धातु के साथ में प्रत्यय लगते हैं वो होते हैं कृत प्रत्यय, तिंग प्रत्यय और विकरण प्रत्यय। 3 धातु के साथ में लगते हैं। जो कभी भी आप डायरेक्ट धातु के साथ में प्रत्यय लगे हुए देखेंगे, जैसे क्त प्रत्यय, क्तवतु प्रत्यय, शत्रु शानच प्रत्यय, ये सभी कृदंत प्रत्यय हैं। और गच्छति, आगच्छति, तीतः, वंदते, वो सभी है वो तिङन्त पदम है, वो भी धातु से लगेंगे। और जो विकर्ण प्रत्यय होते हैं वो तिङन्त पद में ही लगते हैं, सार्वधातुक लकार में। तो सबसे पहले यदि धातु से कोई शब्द बनाते हैं तो धातु से सबसे पहले हम लोग कृत प्रत्यय लगाते हैं। जैसे कम धातु से हम लोग ने त प्रत्यय लगाया तो गत इति हम लोग को प्रातिपदिक मिला, गतः, गता, गतम। उसके फिर बाद में हम लोग सुप प्रत्यय लगा करके सुहोजस अमोक्षस उसका विभक्ति प्रत्यय लगाते हैं। गतः, गतम, गतेन, गताय, ऐसे करके हम लोग भवत शब्द के हिसाब से बनता है। गता, गते, गतः, गतः, गति करके रूप होता है इसमें। ठीक है, तो हमेशा जब कृदंत के क्लास हम लोग करेंगे तो उसका डिस्कशन हम लोग करेंगे। अब पुत्रः शब्द की उत्पत्ति कहां से हुई? पुं नामनो नरकात् त्रायते इति पुत्रः। पुं इति नाम का जो नरक है उससे जो बचाता है हम लोग को, वो पुत्र है। ये हम लोग के पुराण में लिखा गया है। ये नरक से बचाने वाला, जो त्रायते, जो बचाने वाला, रक्षण करने वाला, वो पुत्र होता है। समयः अस्ति, समयः अस्ति वा? हाँ, वदतु महोदय। पुम् इत्यर्थे? नाम है नरक का, वो पुम नाम का जो नरक से जो बचाता है वो पुत्र है। So pum means narak, okay. हाँ, Pum putra, okay. पुम नाम का नरक, पुम नाम का नरक, नाम नहा नरक, उससे जो बचाता है वो पुत्र है। त्रायते, पू और त्रा, पुत्र मिलाकर के पुत्र हुआ। So it is one kind of naraka. हाँ, one kind of नरक। You want to do one more? So we have already done I the will time. have difficulty, महोदय, किन्तु भवन्तः कुर्वन्तु। न वयं समापयामः। किञ्चित् Okay. दीर्घकालम् अद्य मया स्वीकृतम्। परन्तु वयं बहु